नमो नमः। संस्कृत भाषा शिक्षणे भवतां स्वागतम्। संस्कृतेन कथं परिचयः प्राप्तव्यः इति भवन्तः सर्वे पूर्वतन पाठे एव ज्ञातवन्तः। अद्य अन्येन क्रमेण अपि परिचयस्य अन्येषामपि अभ्यासं वयं कुर्मः। अहं विश्वासः। अहं विश्वासः। भवान् कः? अहं सुधीरः। अहं विश्वासः। भवान् कः? अहं मञ्जुनाथः। भवान् कः? अहं उदयनः। उत्तमम्। अहं विश्वासः। भवती का? अहं नर्तकी। ओ, भवती नर्तकी। उत्तमम् उत्तमम्। अहम् अभिनेत्री। भवती का? अहम् अभिनेत्री। अहम्, भवान्, भवती। अहम् विश्वासः। अहम् शिक्षकः। अहम् शिक्षकः। भवान् कः? अहम् छात्रः। भवान् कः? अहम् छात्रः। भवान् कः? अहम् अधिवक्ता। अधिवक्ता। अहम् शिक्षकः। भवती का? अहम् छात्रा। भवती का? अहम् तन्त्रज्ञा। अहम् गृहिणी। भवती का? अहम् शिक्षकी। शिक्षिका। अहम् शिक्षिका। वदतु, भवती का? अहम् शिक्षिका। उत्तमम्। भवान् कः? अहम् तन्त्रज्ञा। भवान् कः? अहम् सैनिकः। भवान् कः? अहम् युवकः। मम नाम अहम्। एतद् वाक्यद्वयं योजयित्वा वयं परिचयं वदामः। अतीव सुखेन परिचयं वदामः। यथा मम नाम विश्वासः, अहं शिक्षकः। एतेन क्रमेण भवन्तः वदन्तु, भवान् वदतु। मम नाम सुधीरः, अहं छात्रः। भवान् वदतु। मम नाम दिनकरः, अहम् अधिवक्ता। उत्तमम्। मम नाम इन्दुशेखरः, अहं तन्त्रज्ञः। मम नाम महादेवी, अहं शिक्षिका। उत्तमम्। मम नाम पंकजा, अहं गृहिणी। मम नाम राजलक्ष्मी, अहं नर्तकी। मम नाम गीता, अहं अभिनेत्री। उत्तमम्। मम नाम हेमा पंचमुखी, अहं अभिनेत्री। मम नाम कुसुमा, अहं गायिका। मम नाम शिल्पा, अहं वैद्या। मम नाम विदिशा, अहं छात्रा। मम नाम विदिता, अहं बालिका। मम नाम गोपालः, अहं कृषिकः। मम नाम गंगारामः, अहं कर्मकरः। मम नाम वासुदेवः, अहं पाचकः। सः उदयनः। सः छात्रः। सः छात्रः वा? आम्, सः छात्रः। आम्, सः छात्रः। तत् कृष्णफलकं वा? आम्, तत् कृष्णफलकम्। सा सरस्वती वा? आम्, सा सरस्वती। सा गृहिणी वा? आम्, सा गृहिणी। सा तंत्रज्ञा वा? आम्, सा तंत्रज्ञा। सा अभिनेत्री वा? आम्, सा अभिनेत्री। आम्, सा गृहिणी। सा तंत्रज्ञा वा? आम्, सा तंत्रज्ञा। सा अभिनेत्री वा? आम्, सा अभिनेत्री। आम्, सा गृहिणी। आम्, सा अभिनेत्री। आम्, सा तंत्रज्ञा। सः दिनकरः। सः वैद्यः वा? न। सः वैद्यः न। न। सः वैद्यः न। सः छात्रः वा? न। सः छात्रः न। न। सः वैद्यः न। सः छात्रः वा? न। सः छात्रः न। न।
सः वैद्यः न न सः छात्रः न न एतत् पुस्तकं न एतत् फलं वा आम् तत् फलम् एतत् फेनकं वा आम् तत् फेनकम् एतत् उपनेत्रं वा आम् तत् उपनेत्रम् एतत् पुस्तकं वा न तत् पुस्तकं न कङ्कतं तत् कङ्कतम् उत्तमम् श्रेयसः छात्रः वा आम् श्रेयसः छात्रः दिनकरः अधिवक्ता वा आम् दिनकरः अधिवक्ता चन्द्रिका अभिनेत्री वा न चन्द्रिका अभिनेत्री न इन्दुशेखरः दुष्टः वा आम् इन्दुशेखरः दुष्टः प्रशान्तः सज्जनः वा आम् आम् प्रशान्तः सज्जनः संस्कृतं सरलं वा संस्कृतं सरलं संस्कृतं मधुरं वा संस्कृतं मधुरं सत्यं संस्कृतं मधुरम् इदानीम् अहं वदामि भवन्तः अपि अभिनयं कुर्वन्तु आम् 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 न न न न उत्तिष्ठतु तस्य नाम उदयनः तस्य नाम उदयनः तस्य नाम किम् तस्य नाम उदयनः तस्य नाम श्रेयसः तस्य नाम किम् तस्य नाम श्रेयसः तस्य नाम इन्दुशेखरः कस्य नाम इन्दुशेखरः तस्य नाम इन्दुशेखरः कस्य नाम इन्दुशेखरः तस्य नाम इन्दुशेखरः कस्य नाम प्रशान्तः तस्य नाम प्रशान्तः उत्तिष्ठतु तस्याः नाम राजेश्वरी तस्याः नाम किम् तस्याः नाम राजेश्वरी उत्तिष्ठतु तस्याः नाम चन्द्रिका तस्याः नाम किम् तस्याः नाम चन्द्रिका कस्याः नाम चन्द्रिका तस्याः नाम चन्द्रिका तस्याः नाम श्रीलक्ष्मीः तस्याः नाम किम् तस्याः नाम श्रीलक्ष्मीः कस्याः नाम श्रीलक्ष्मीः तस्याः नाम श्रीलक्ष्मीः उत्तमम् तस्य नाम इन्दुशेखरः एतस्य नाम सुधीरः तस्य नाम इन्दुशेखरः एतस्य नाम सुधीरः एतस्य नाम इन्दुशेखरः तस्य नाम सुधीरः एतस्य नाम किम् एतस्य नाम सुधीरः एतस्य नाम किम् एतस्य नाम मञ्जुनाथः तस्य नाम किम् एतस्य नाम शशिधरः तस्याः नाम शान्तला तस्याः नाम शान्तला एतस्याः नाम राजलक्ष्मीः एतस्याः नाम शान्तला तस्याः नाम राजलक्ष्मीः तस्याः नाम राजलक्ष्मीः एतस्याः नाम किम् एतस्याः नाम राजलक्ष्मीः एतस्याः नाम किम् एतस्याः नाम गीता तस्याः नाम किम् एतस्याः नाम पङ्कजा तस्याः नाम किम् एतस्याः नाम महादेव घटी घटी सुधीरस्य घटी कस्य घटी सुधीरस्य घटी कस्य घटी सुधीरस्य घटी मुखम् कस्य मुखम् सुधीरस्य मुखम् कस्य मुखम् सुधीरस्य मुखम् उपनेत्रम् कस्य उपनेत्रम् सुधीरस्य उपनेत्रम् कस्य नासिका सुधीरस्य नासिका कस्य कर्णः
सुधीरस्य कर्णः घटी घटी गीतायाः घटी कस्याः घटी गीतायाः घटी कस्याः घटी गीतायाः घटी कस्याः कंकणं स्यूतः पंकजायाः स्यूतः कस्याः स्यूतः पंकजायाः स्यूतः करवस्त्रं कस्याः करवस्त्रं प्रियायाः उत्तिष्ठतु ददातु कुञ्चिका कुञ्चिका शांतलायाः कुञ्चिका कस्याः कुञ्चिका शांतलायाः कुञ्चिका कस्याः कुञ्चिका शांतलायाः कुञ्चिका सा देवी देवी देव्याः नाम सरस्वती देव्याः नाम किम् देव्याः नाम सरस्वती एषा नर्तकी आभूषणम् आभूषणम् कस्याः आभूषणम् नर्तक्याः आभूषणम् कस्याः आभूषणम् नर्तक्याः आभूषणम् गृहिणी सा गृहिणी कंठहारः कस्याः कंठहारः गृहिण्याः कंठहारः कस्याः कंठहारः गृहिण्याः कंठहारः उत्तमम् पुस्तकम् पुस्तकस्य नाम श्रीमद्भगवद्गीता पुस्तकस्य नाम किम् पुस्तकस्य नाम श्रीमद्भगवद्गीता काव्यम् काव्यस्य नाम श्रीभार्गवराघवीयम् काव्यस्य नाम किम् काव्यस्य नाम श्रीभार्गवराघवीयम् अस्माकं देशस्य नाम किम् अस्माकं देशस्य नाम भारतम् देशस्य नाम किम् देशस्य नाम भारतम् शिक्षकस्य नाम किम् शिक्षकस्य नाम विश्वासः साधु साधु उदयनः उदयनस्य सुधीरः सुधीरस्य गीता गीतायाः प्रिया प्रियायाः राजेश्वरी राजेश्वर्याः श्रीलक्ष्मी श्रीलक्ष्म्याः एवं रूपाणि भवन्ति वयम् इदानीम् एकम् अभ्यासं कुर्मः रामः अस्ति सर्वे रामस्य वदन्ति रामः रामस्य कृष्णः कृष्णस्य प्रमोदस्य बाहुलालस्य रामानन्दस्य रामचरणस्य राधेश्यामस्य शिशिरस्य फलस्य पुष्पस्य मन्दिरस्य नगरस्य सीतायाः सीतायाः वदन्तु सीतायाः रामायाः अनितायाः भारत्याः वदन्तु भारत्याः नद्याः लेखन्याः
राखी राख्याः अङ्कजन्याः रामस्य रामस्य बहु समीचीनम् रामः दशरथस्य पुत्रः रामः कस्य पुत्रः रामः दशरथस्य पुत्रः कृष्णः वसुदेवस्य पुत्रः कृष्णः कस्य पुत्रः कृष्णः वसुदेवस्य पुत्रः रामः सीतायाः पतिः रामः कस्याः पतिः रामः सीतायाः पतिः लक्ष्मणः ऊर्मिलायाः पतिः लक्ष्मणः कस्याः पतिः लक्ष्मणः ऊर्मिलायाः पतिः कृष्णः रुक्मिण्याः पतिः कृष्णः कस्याः पतिः कृष्णः रुक्मिण्याः पतिः वसुदेवः देवकी वसुदेवः कस्याः पतिः वसुदेवः देवक्याः पतिः उत्तमम् दिल्ली भारतस्य राजधानी दिल्ली कस्य राजधानी दिल्ली भारतस्य राजधानी लखनऊ कस्य राजधानी लखनऊ उत्तर प्रदेशस्य राजधानी बेंगलुरु कस्य राजधानी बेंगलुरु कर्नाटकस्य राजधानी बहु समीचीनम् वाल्मीकिः रामायणस्य लेखकः वाल्मीकिः कस्य लेखकः वाल्मीकिः रामायणस्य लेखकः व्यासः महाभारतस्य लेखकः व्यासः कस्य लेखकः व्यासः महाभारतस्य लेखकः उत्तमम् वयम् इदानीम् एकम् अभ्यासं कुर्मः अहम् एकं कोष्टकं दर्शयामि सर्वे अभ्यासं कुर्मः दशरथः पुत्रः रामः दशरथस्य पुत्रः रामः वदन्तु दशरथस्य पुत्रः रामः उत्तमम् शिवस्य पुत्रः गणेशः वसुदेवस्य पुत्रः कृष्णः रामस्य पुत्रः मेघनादः रामस्य पुत्रः यवः धृतराष्ट्रस्य पुत्रः दुर्योधनः अर्जुनस्य पुत्रः अभिमन्युः रघुवंशस्य लेखकः कालिदासः रघुवंशस्य लेखकः कालिदासः रामायणस्य लेखकः वाल्मीकिः महाभारतस्य लेखकः व्यासः हर्षचरितस्य लेखकः बाणः कर्णभारतस्य लेखकः भासः उत्तमम् उत्तमम् सीतायाः पतिः रामः वदन्तु सीतायाः पतिः रामः ऊर्मिलायाः पतिः लक्ष्मणः सत्यभामायाः पतिः कृष्णः